श्रीगुरुभ्यो नमः। हरिः ओम्। आगमार्थं तु देवानाङ्गमनार्थं रक्षतां गुरुघण्टारवन्नित्यं देवताह्वादलाञ्छनं केसरक्षोहर श्रीबान्धवादवनाथः अनेन घण्टामभ्यर्थवादयेत्तामरोहरं देहो देवालयः प्रोक्तो जीवो देवस्वाशिवः यजैर्ज्ञाननिर्माल्यं गों भावेन उत्तप्तोत्रकान्तरेण रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकविलसति स्तम्भैश्चहिमेषुवैः द्वारैश्चावररत्नाजखचिते शोभावहि पण्डितैः तत्रान्नीरवचित्रशङ्करवलैः प्रोद्भासैः स्वस्तिकैः मुक्ताजालविलम्बरमण्डपयुतैश्चरोपानकैः नानारत्नविरमिदेश्चकलशैरत्चन्द्रोभावकं माणिक्योज्ज्वलदैवदैः लक्ष्मीविलासात्पदं ध्यायेर्मण्डपवर्तने षोडशे एवविधं सारकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीमहाधात्रैर्मविधात्रैर्वः दक्षिणद्वारे द्वारश्रीर्वाचन्दार्वा प्रथमदार्वः पश्चिमद्वारे द्वारश्रीर्वाजजार्वा विजयार्वः उत्तरद्वारे द्वारश्रीर्महाशङ्खनिधजैर्वः पुष्पनिधजैर्वः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्मातिशेरगुरुपारम्यक्रमेण स्वगुरुपादाम्बुजं यावत्ता प्रणौमि आसन्द्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलादराजरवः पृथ्वीत्वया धृता लोका देवीत्वं विष्णुनाथः पञ्चधारयवान् देवी पवित्रं गुरुशासनं पूर्वासनाजरवः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्धुर्वाचिना तीक्ष्णदमष्ट्रमः कायाकृत्वान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्दु भूताद्या सर्वे ते भूमिभारकाः सर्वेषामविरोधेन ब्रह्मकं समारभे। ओं क्षं रं लं यम् अस्त्राय फट। ओं गुंगुरुभ्यो नमः। गङ्गणवरजैर्मातुं दुर्गाजीर्माक्षं क्षेत्रपालार्वसं सरस्वती मामं परमात्मने वा प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भोः ओं भुवः ओं स्वहं वः ओं जनः तपः ओं सत्यम् ओमापोज्योतिरहोबलं ब्रह्मभूर्भुवस्वरों ओं नमो नारायणाय। गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तोषी गंगे श्रीभागीरथी तच्छञ्जो रावणी भय गातुं यज्ञाजा गातुं यज्ञपतये दैवी स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भयशतं हिन्दो स्त्रिवरे शञ्चतुष्पदे ओं शान्तिः आत्मशरीरस्तुकलशार्त्रं करिष्ये। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्योर्मा ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि। आत्मनेर्वा अंतरात्मने परमात्मने नमः। गन्धपुष्पाक्षतधूपदीपनैवेद्यनमस्कारादि सर्वोपचार पूजा समर्पयामि। दक्षिणदिग्भागे भूमौ चतुर्स्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षालितमाधारं शङ्खन्निधाय ओम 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 इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नृभव ठम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये प्रणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गंगा सरस्वती पाञ्चजन्यायुग्मे पद्मगर्भाय देवीः तन्न शङ्खः प्रचोदयात्। पाञ्चजन्यायुग्मे पद्मगर्भाय देवीः तन्न शङ्खः प्रचोदयात्। पाञ्चजन्यायुग्मे पद्मगर्भाय देवीः तन्न शङ्खः प्रचोदयात्। शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष आत्मानं प्रोक्ष शङ्खमध्यस्य तन्तोजं भ्रातरं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत्। भो दीपदेवीरूपस्त्वं कर्मसाह्यैः विघ्नकृत यावत् कर्म समाप्ति स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारयन्त्रा नमः महालक्ष्मी नमः। षोडशोपचारपूजा समर्पयामि। करिष्यमाण कर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ओम स्ते स्वाक्षराङ्गे हित्वा गणपतिं ध्यायेत्। ओम गणानां त्वा गणपतिं भवामहे कविं कवीरमुपमश्रवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा शृण्वन्नोतिभिस्सेदसादनम्। ओम भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणाधीश्वराय नमः। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि हस्तयोः अर्घ्यार्घ्यं समर्पयामि। मुखे आचमनीयमाचमनीयं समर्पयामि। स्नानं समर्पयामि वस्त्रमपि समर्पयामि। आवरणं समर्पयामि गन्धपुष्पाक्षरान् समर्पयामि। धूपमाग्रापयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेयस्त्रिपदेवानां धूपोऽयं प्रतिगृह्यतां। धूपमाग्रापयामि। राज्यं त्रिवर्तनयुक्तं वन्धे राजोचितं मया दीपं ग्रहाण देवेश दीपं दर्शयामि।
नैवेद्यार्थे ओम विश्वामित्रः ऋषिः गायत्री छन्दसविदारयुता तत्सवितुर्वरेण्यं देवश्रीभिः धियो जो नः प्रचोदयात् तच्छमृते भव सत्यं वर्तेन परिषञ्चामि महागणपतये नमः नैवेद्यार्थे कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्मृते स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा अवदानाय स्वाहा समानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया परिरक्षितां देवदेवमृतमानीयं समर्पयामि समर्पितकदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने विनियोगः नीराजनार्थे पुष्पाक्षरां समर्पयामि सकलाराधनैश्वर्चितमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य पतिनामजगं हितेने विनामसे यामश्वं पोषयित्वा सरो वृणातीर्षे क्षेत्रमानाजरमः वास्तो अष्पदे प्रतिजानीह्यस्मान् स्वामेषो अनमीवो भवानः यत्त्वेमहे प्रतितन्नो जुषस्वसन्न एधिद्विपदे छन्दसुपदे अमीवः वास्तो अष्पदे विश्वारूपाण्या विशन् सखा आसुरेव एदिनः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ओम सुमुखश्चैकरन्दश्च हिरण्यगर्भः समवर्तनाग्ने भूतस्य जातः प्रदेकासेत् सदाधार पृथिवीन्द्यापदे माङ्गस्मै देवाय हविषा विधेम सुवर्णपुष्पदक्षिणां समर्पयामि ओम सुमुखश्चैकरन्दश्च कपिलो गजकर्णकः लम्बोदरश्च विगणो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निरायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं वसन्तवदनौ उद्याजेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वता मन्वन्तरे कलियुगे प्रथमपादे दीपे भारतवर्षे भरतखण्डे महामेरो दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिष्टिसंवत्सराणां मध्ये क्रोधिनामत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे कृष्णपक्षेद्या एकादश्यायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तकृतक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासरया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः चित्रासु अनेकासु पशुपक्षिमृगादयो निषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः रतीशनामधेयस्य अश्विनी नक्षत्रेणास्य महेशकुमारनामधेयस्य आर्द्रानक्षत्रेणास्य मुत्तुराजनामधेयस्य मघानक्षत्रेणास्य बालकृष्णनामधेयस्य पूर्वाषाढानक्षत्रेणास्य वनिता हूगार्नहूगरनामधेयस्य स्वातिनक्षत्रेणास्य हनुमं कलवार्नाम्याः उत्तरापृकुनिनक्षत्रेणातायाः कलिवसंयनामधेयस्य रोहिणीनक्षत्रेणातस्य पुष्पलतानाम्याः स्थानक्षत्रेणातायाः मुत्तुराजनामधेयस्य श्रीनिवासनामधेयस्य श्रीनिवास फणवीनामधेयस्य आश्लेषानक्षत्रेणास्य लिङ्गप्प नीलप्पमणिवालनामधेयस्य पुनरसोनक्षत्रेणास्य सुजित शेट्टिनामधेयस्य चित्तानक्षत्रेणास्य किरणमोहन नायकनामधेयस्य भरणीनक्षत्रेणास्य मनोजनामधेयस्य पूर्वाषाढानक्षत्रेणास्य नारायण नागवेणी भट्ट नामधेयस्य उत्तराफल्गुनीनक्षत्रेणास्य अक्कमहादेवी नाम्न्याः आश्लेषानक्षत्रेणातायाः भरतेशनामधेयस्य आर्द्रानक्षत्रेणास्य कार्तिकनामधेयस्य आर्द्रानक्षत्रेणातस्य अभिषेक अगसगिनामधेयस्य उत्तराभाद्रानक्षत्रेणास्य नागराजनामधेयस्य अनुराधानक्षत्रेणास्य शङ्करनागधेयस्य नामधेयस्य भरणीनक्षत्रेणास्य विजयकुमार सञ्जय हडपदनामधेयस्य धरिष्ठानक्षत्रेणास्य विष्णुवर्धननामधेयस्य आश्लेषानक्षत्रेणास्य रघुनन्दननामधेयस्य रोहिणीनक्षत्रेणास्य अविनाशनामधेयस्य स्वातिनक्षत्रेणास्य बिन्दुनाम्याः अश्विनीनक्षत्रेणातायाः शिवकुमारनामधेयस्य वृहदानक्षत्रेणास्य निरञ्जननामधेयस्य ज्येष्ठानक्षत्रेणास्य जुडानाम्याः मघानक्षत्रेणातायाः जयरामनागेश बानावळिकरनामधेयस्य मूलानक्षत्रेणास्य अक्षयकुमारनामधेयस्य कृत्तिकानक्षत्रेणास्य महेश होङ्गल्नामधेयस्य कृत्तिकानक्षत्रेणास्य मेदिनी शास्त्री नाम्न्याः पुनर्वसुनक्षत्रेणातायाः मुक्ता टोटिगरनामधेयस्य धृष्टानक्षत्रेणास्य कार्तिकनामधेयस्य उत्तराभाद्रानक्षत्रेणास्य भीमाशङ्करहूगारनामधेयस्य मूलानक्षत्रेणास्य मारुति नामधेयस्य अश्विनीनक्षत्रेणास्य उषा रुद्रेश नामधेयस्य स्थानक्षत्रेणास्य बडवी नामधेयस्य नाम्न्याः पूर्वाषाढानक्षत्रेणातायाः मञ्जुनाथनामधेयस्य मघानक्षत्रेणास्य चामराज रवीन्द्र मालदिन्नि नामधेयस्य आर्द्रानक्षत्रेणास्य मनोजनामधेयस्य पूर्वाभाद्रानक्षत्रेणास्य पुष्पराजनामधेयस्य चित्तानक्षत्रेणास्य आदर्शचिक्कोडिनामधेयस्य
धनिष्ठानकृतेनस्य प्रवीण शेठ नामधेयस्य चित्तानकृतेनस्य उदय कुमार शिवयोगप्प हंपाणि नामधेयस्य मृगशिरानकृतेनस्य तन्मय नामधेयस्य विशाखानकृतेनस्य समर्थ भिन्नाल नामधेयस्य शतविशानकृतेनस्य मुनिराज नामधेयस्य मघानकृतेनस्य नवीन कृष्ण नामधेयस्य स्थानकृतेनस्य महेश बाबू नामधेयस्य उत्तराषाढानकृतेनस्य पूजा श्रीनाम्याः स्थानकृतेनः नरसिंहे गौडनामधेयस्य पुष्यानकृतेनस्य मोहन नामधेयस्य अश्विनीनकृतेनस्य शिवकुमार नामधेयस्य श्रवणानकृतेनस्य किशोर नामधेयस्य मृगरानकृतेनस्य विजयकुमार नामधेयस्य स्थानकृतेनस्य मंजुनाथ नामधेयस्य मघानकृतेनस्य रम्या शेरी नाम्न्याः पूर्वाषाढनकृतेजातायाः नवीन नामधेयस्य अनुराधानकृतेजातस्य अरुण कुमार नामधेयस्य चित्तानकृतेजातस्य शिवकुमार खादरगी नामधेयस्य अश्विनकृतेजातस्य प्रसन्न नामधेयस्य उत्तराषाढनकृतेजातस्य नित्यप्रिया नाम्न्याः अनुराधानकृतेजातायाः शुभा रमेश नामधेयस्य उत्तराषाढनकृतेजातस्य चंद्रशेखर शेट्टी नामधेयस्य अश्विनकृतेजातस्य गिरीश बेल्लिकट्टी नामधेयस्य रोहिणीनकृतेजातस्य चिन्मयी सोमक्कळनामधेयस्य अश्विनकृतेजातस्य हालेश नामधेयस्य अनुराधानकृतेजातस्य शान्तप्प नामधेयस्य मूलानकृतेजातस्य हर्षा नामधेयस्य शेषानकृतेजातस्य नोमिका नाम्न्याः ज्येष्ठानकृतेजातायाः संतोष नामधेयस्य पूर्वाभृकुनीनकृतेजातस्य सौम्या नाम्न्याः सौम्यश्री नाम्न्याः पूर्वाभाद्रानकृतेजातायाः जगदीश पूजारी नामधेयस्य स्वातिनकृतेजातस्य भूमिका नाम्न्याः उत्तराषाढनकृतेजातायाः हेमन्त नामधेयस्य स्वातिनकृतेजातस्य बालचन्द्र नामधेयस्य रुद्रानकृतेजातस्य शिवशरण नामधेयस्य उत्तराभृकुनीनकृतेजातस्य गोपालशेट्टी नामधेयस्य शतभिषानकृतेजातस्य मल्लिकार्जुन नामधेयस्य मघानकृतेजातस्य रूपा नाम्न्याः मूलानकृतेजातायाः अश्वी नाम्न्याः धनिष्ठानकृतेजातस्य हरीश लक्ष्मी हरीश नामधेयस्य अश्विनकृतेजातस्य गीता नाम्न्याः अश्विनकृतेजातायाः सागर नामधेयस्य अश्विनकृतेजातस्य श्रीप्रिया नाम्न्याः वेदीनकृतेजातायाः जयराम नामधेयस्य अश्विनकृतेजातस्य मधुसूदन नामधेयस्य स्थानकृतेजातस्य श्रीनंदन भट्ट नामधेयस्य अनुराधानकृतेजातस्य दिनेश नामधेयस्य भरणीनकृतेजातस्य सतीश शेट्टी नामधेयस्य शतविशानकृतेजातस्य अविनाश नामधेयस्य मूलानकृतेजातस्य किरण कुमार नामधेयस्य उत्तराषाढनकृतेजातस्य जयराज कलकर्णी नामधेयस्य विशाखानकृतेजातस्य हर्षित गौड निघन गौड नामधेयस्य पुरसोनकृतेजातस्य राजगोपालाचार्य नामधेयस्य स्थानकृतेजातस्य राजा नाम सिद्धनगिरि नामधेयस्य भरणीनकृतेजातस्य विष्णु नामधेयस्य रोहिणीनकृतेजातस्य विनायक नामधेयस्य भरणीनकृतेजातस्य यशस्विनी नाम्न्याः मूलानकृतेजातायाः अभिषेक नामधेयस्य आर्द्रानकृतेजातस्य नागराज नामधेयस्य अनुराधानकृतेजातस्य जगदीश हिरेमठ नामधेयस्य ज्येष्ठानकृतेजातस्य राकेश नामधेयस्य स्वातिनकृतेजातस्य नेत्रा नाम्न्याः अश्विनकृतेजातायाः मौर्यराम नामधेयस्य पूर्वाभृकुनीनकृतेजातस्य संदीप नामधेयस्य अश्विनकृतेजातस्य रवि नामधेयस्य पूर्वाषाढनकृतेजातस्य रविशंकरमूर्ति नामधेयस्य आर्द्रानकृतेजातस्य वृषा देवाडिगा नाम्न्याः भरणीनकृतेजातायाः नटराज नामधेयस्य अनुराधानकृतेजातस्य मालतेश नयना माडूर नामधेयस्य पुष्यानकृतेजातस्य सुकन्या नाम्न्याः अश्विनकृतेजातायाः शिल्पा नाम्न्याः रेवतीनकृतेजातायाः मंजुनाथ पाटिल नामधेयस्य स्थानकृतेजातस्य पूर्णिमा नाम्न्याः चित्तानकृतेजातायाः चन्दना नाम्न्याः रेवतीनकृतेजातस्य भुवनेश्वरी शीलवन्तर नामधेयस्य पुष्यानकृतेजातस्य ज्यामकरेश्वर नामधेयस्य आर्द्रानकृतेजातस्य रघुराम नामधेयस्य भरणीनकृतेजातस्य दीक्षित आराध्या नाम्न्याः उत्तराभाद्रानकृतेजातायाः दिशांत नामधेयस्य आश्लेषानकृतेजातस्य मंजुनाथ नामधेयस्य रोहिणीनकृतेजातस्य नवीन पवित्रा नाम्न्याः श्रवणानकृतेजातस्य वेंकटेश नामधेयस्य रोहिणीनकृतेजातस्य प्रतिभा नाम्न्याः उत्तराभृकुनीनकृतेजातायाः विरूपाक्ष नामधेयस्य रोहिणीनकृतेजातस्य हालेश नामधेयस्य मूलानकृतेजातस्य सुधीर शेट्टी नामधेयस्य अनुराधानकृतेजातस्य संतृप्ति रई नाम्न्याः पुनर्वसोनकृतेजातायाः चंद्रदर्शन नामधेयस्य रेवदीनकृतेजातस्य महेश गुरुनाथ शास्त्री नामधेयस्य श्रवणानकृतेजातस्य विनय कुमार नामधेयस्य विशाखानकृतेजातस्य कुमार नामधेयस्य पूर्वाषाढनकृतेजातस्य परमेश नामधेयस्य पूर्वाफल्गुनीनकृतेजातस्य रवीश नामधेयस्य पुष्यानकृतेजातस्य लक्ष्मी जयलक्ष्मी नाम्न्याः अश्विनकृतेजातायाः युवराज नामधेयस्य ज्येष्ठानकृतेजातस्य त्रिनेत्र नामधेयस्य विशाखानकृतेजातस्य तुषत गौड नामधेयस्य विशाखानकृतेजातस्य चंद्रशेखर नामधेयस्य रेवतीनकृतेजातस्य मंजुनाथ नामधेयस्य आर्द्रानकृतेजातस्य प्रकाश रेड्डी नामधेयस्य आर्द्रानकृतेजातस्य गायत्री नाम्न्याः धनिष्ठानकृतेजातायाः गोपाल नामधेयस्य पूर्वाषाढनकृतेजातस्य मरुळसिद्धस्वामी नामधेयस्य मघानकृतेजातस्य विरूपाक्ष
उरुकड्लिनामधेयस्य मूलानक्तेजस्य उदयकुमारनामधेयस्य कृतिकानक्तेजस्य हरिणीनाम्न्याः पुनोसोनक्तेजाताजाः अथर्व अलबण्डिनामधेयस्य आश्लेषानक्तेजस्य लोहितनामधेयस्य धरणीनक्तेजस्य बसय्य मणिमठनामधेयस्य रेवतीनक्तेजस्य कल्याणकुमारनामधेयस्य परिसरानक्तेजस्य चन्द्रशेखरनामधेयस्य रेवतीनक्तेजस्य मोहनकुमारनामधेयस्य पूराफलकुनीनक्तेजस्य निखिलनामधेयस्य अश्विनीनक्तेजस्य रोहित दोड्डमणिनामधेयस्य स्वातिनक्तेजस्य रघुनामधेयस्य पूराषाढनक्तेजस्य निश्चल नामधेयस्य अनुराधानक्तेजाता जातस्य मंजुनाथनामधेयस्य मघानक्तेजस्य काव्यानाम्न्याः हस्तानक्तेजाताजाः पुष्पलतानाम्न्याः पूराफल्गुनीनक्तेजाताजाः श्रीनिवासनामधेयस्य उत्तराषाढनक्तेजस्य राजेशनामधेयस्य उत्तराफल्गुनीनक्तेजस्य भानुप्रकाशनामधेयस्य पूराषाढनक्तेजातस्य श्रीनिवासनामधेयस्य अश्विनीनक्तेजस्य आदर्शनामधेयस्य शतविशानक्तेजस्य पूर्विकरञ्जननामधेयस्य हस्तानक्तेजस्य गुरुप्रसादनामधेयस्य धनिष्ठानक्तेजस्य श्रीरामरेड्डी पेट्लूर नामधेयस्य चित्तानक्तेजस्य बालू नामधेयस्य रोहिणीनक्तेजस्य राजेश कुमार नामधेयस्य चित्तानक्तेजस्य गौतम नामधेयस्य शतभिषानक्तेजस्य इळयराजन् नामधेयस्य रेवतीनक्तेजस्य अश्विनाम्न्याः रोहिणीनक्तेजाताजाः दीपक मास्की नामधेयस्य उत्तराषाढनक्तेजस्य वीरेशनामधेयस्य रोहिणीनक्तेजस्य राघवेन्द्रजोगिनामधेयस्य स्वातिनक्तेजस्य महादेवीनाम्न्याः अश्विनक्तेजाताजाः गुरुराजनामधेयस्य स्वातिनक्तेजस्य मंजुनाथनामधेयस्य अश्विनक्तेजस्य विक्रम कृष्णप्प क्षीरनल्लिनामधेयस्य चित्तानक्तेजस्य शिवराजनामधेयस्य श्रवणानक्तेजस्य गुरुम्म दूरम्म मेल्मरिनाम्न्याः अश्विनक्तेजाताजाः कुट्टूरेशनामधेयस्य रेवतीनक्तेजस्य श्रीनिवासकामतनामधेयस्य शतविशानक्तेजस्य मोहननामधेयस्य पूर्वाफल्गुनीनक्तेजस्य राजेशकुमारनामधेयस्य चित्तानक्तेजस्य नित्यश्रीनाम्न्याः कृतिकानक्तेजाताजाः पनुश्रीनाम्न्याः परिसरानक्तेजाताजाः जमुनानाम्न्याः उत्तराभाद्रानक्तेजाताजाः शैलजा हेगडनामधेयस्य रेवतीनक्तेजस्य अमिता पाटिल नामधेयस्य चित्तानक्तेजस्य शशिकुमारनामधेयस्य अनुराधानक्तेजाताजाः जातस्य सुमति लोकेश नामधेयस्य अश्विनक्तेजस्य महेश नामधेयस्य मघानक्तेजस्य किशोर कुमार मार्कल नामधेयस्य भरणीनक्तेजस्य पुनीत कुमार नामधेयस्य उत्तराभाद्रानक्तेजस्य मेघना भट्ट नामधेयस्य ज्येष्ठानक्तेजस्य भास्कर नायक नामधेयस्य मूलानक्तेजस्य प्रशांत नामधेयस्य अश्विनक्तेजस्य स्वप्ना नाम्न्याः भरणीनक्तेजाताजाः नवीन कुमार नामधेयस्य रोहिणीनक्तेजस्य शिवराज नामधेयस्य शतभिषानक्तेजस्य हंसिकानाम्न्याः हंसिकानाम्न्याः आश्लेषानक्तेजाताजाः शिल्पानाम्न्याः पूर्वाषाढनक्तेजाताजाः उषा सरस्वती नाम्न्याः श्रवणानक्तेजाताजाः विश्वनाथनामधेयस्य रोहिणीनक्तेजस्य रङ्गनाथनामधेयस्य स्वातिनक्तेजस्य हेमन्तनामधेयस्य रोहिणीनक्तेजस्य सविता संगप्प नाडगौडरनामधेयस्य शतविशानक्तेजस्य श्रीनिवासमूर्तिनामधेयस्य अनुराधानक्तेजस्य साकम्मानाम्न्याः शतविशानक्तेजाताजाः भास्कर शिवराम हेगडेनामधेयस्य उत्तराषाढनक्तेजस्य भारत आचार्यनामधेयस्य धनिष्ठानक्तेजस्य प्रेमगौडनामधेयस्य श्रवणानक्तेजस्य प्रेमलतानाम्न्याः विक्रम नामधेयस्य चित्तानक्तेजस्य दिलीप नामधेयस्य उत्तराफल्गुनीनक्तेजस्य प्रकाशवीरप्प नावल्ली नामधेयस्य कृतिकानक्तेजस्य सोनू नामधेयस्य प्रणीनक्तेजस्य अभिलाष नामधेयस्य धरणीनक्तेजस्य उमेश नामधेयस्य कृतिकानक्तेजस्य नागरत्नानाम्न्याः पुनोसोनक्तेजाताजाः निरञ्जनराव नामधेयस्य स्वातिनक्तेजस्य दर्शन नामधेयस्य पूर्वाषाढनक्तेजस्य सुरेश बाबु नामधेयस्य पुष्यानक्तेजस्य धन्वित नामधेयस्य पूर्वाषाढनक्तेजस्य सिद्धगम्म नामधेयस्य पुष्यानक्तेजस्य तेजेशनामधेयस्य अनुराधानक्तेजाताजाः नवीन भंगी नामधेयस्य स्वातिनक्तेजस्य नागराज नामधेयस्य अनुराधानक्तेजस्य महेश नामधेयस्य अश्विनक्तेजस्य शिवकुमार नामधेयस्य श्रवणानक्तेजस्य वल्लभी नाम्न्याः उत्तराषाढनक्तेजाताजाः जगदीश महाडिकर नामधेयस्य श्रवणानक्तेजस्य सौम्यश्रीनाम्न्याः पूर्वाभाद्रानक्तेजाताजाः सवितानाम्न्याः विशाखानक्तेजाताजाः जयलक्ष्मी नाम्न्याः उत्तराभाद्रानक्तेजाताजाः सुधा नाम्न्याः शतभिषानक्तेजाताजाः हरीश नामधेयस्य पुष्पनोसोनक्तेजस्य दिव्या नायक नाम्न्याः रेवतीनक्तेजाताजाः लोहित नायक नामधेयस्य अश्विनक्तेजातस्य भारत नामधेयस्य ज्येष्ठानक्तेजस्य चन्द्रकान्त नामधेयस्य मृगशिरानक्तेजस्य राजशेखर नामधेयस्य अश्विनक्तेजस्य यल्लप्प कळसन्नवर नामधेयस्य उत्तराफल्गुनीनक्तेजस्य प्रशांत नायक नामधेयस्य स्वातिनक्तेजस्य अजय नामधेयस्य मृगशिरानक्तेजातस्य जनार्दन नामधेयस्य उत्तराषाढनक्तेजस्य यश गौडहाडिकल नामधेयस्य ज्येष्ठानक्तेजस्य अश्वत्थ नरसिंह नामधेयस्य स्वातिनक्तेजस्य श्रीनाथयान नामधेयस्य कृतिकानक्तेजस्य मंजुनाथनामधेयस्य मघानक्तेजस्य शिवबसवय्य प्रभुलिंगय्य हिरेमठ नामधेयस्य
पुष्यानकृतेजस्य प्रदीपनामधेयस्य श्रीनकृतेजस्य धीरेन्द्रनामधेयस्य अनिष्टानकृतेजस्य प्रशान्तनामधेयस्य आश्लेषानकृतेजस्य भुवनगौड नागप्पनवर्नामधेयस्य स्वातीनकृतेजस्य महेश बाबुनामधेयस्य मृषरानकृतेजस्य मोहन नेल्लीनामधेयस्य उत्तराफल्गुनीनकृतेजस्य मोहनकुमार नामधेयस्य पूर्वाफल्गुनीनकृतेजस्य करुणाकरनामधेयस्य मृषरानकृतेजस्य काशीनाथनामधेयस्य हस्तानकृतेजस्य आशानाम्याः कृतिकानकृतेजातायाः तेजेश्वरनामधेयस्य विशाखानकृतेजस्य तेजांश अरविन्दकलालनामधेयस्य शतभिषानकृतेजस्य सान्वीनाम्याः उत्तराषाढानकृतेजातायाः कुशल परशुराम अम्मनवर्नामधेयस्य विशाखानकृतेजातस्य सुरेश हिरेमठनामधेयस्य मूलानकृतेजातस्य शङ्करनामधेयस्य श्रवणानकृतेजातस्य शिवाजीरावनामधेयस्य श्रवणानकृतेजातस्य सन्देशनामधेयस्य शतभिषानकृतेजातस्य सचिन सुवर्णानामधेयस्य अश्विनकृतेजातस्य चेतनानाम्याः अश्विनकृतेजातायाः अभिषेकनामधेयस्य कृत्तिकानकृतेजातस्य गंगाधरनामधेयस्य आर्द्रानकृतेजातस्य यशोधा नाम्याः मूलानकृतेजातायाः सरोजा मिरजकरनामधेयस्य विशाखानकृतेजातस्य सोमशेखर दुर्गडिनामधेयस्य ज्येष्ठानकृतेजातस्य भूमिका अशोक बिळगिनामधेयस्य हस्तानकृतेजातस्य प्रवीण सतीश कुत्तूर हुल्लूरनामधेयस्य वघानकृतेजातस्य उपमा शेट्टीनाम्याः अनुराधानकृतेजातायाः सन्देशनामधेयस्य मूलानकृतेजातस्य विद्यानाम्याः रोहिणीकृतेजातायाः जयप्रकाशनामधेयस्य आर्द्रानकृतेजातस्य रितिन्नामधेयस्य चित्तानकृतेजातस्य श्रीशनामधेयस्य शतभिषानकृतेजातस्य पूजानाम्याः श्रवणानकृतेजातायाः राजू होन्नाळीनामधेयस्य स्वातीनकृतेजातस्य उपमानाम्याः शतभिषानकृतेजातायाः हेमलतानाम्याः पुष्यानकृतेजातायाः आशा जाधूनामधेयस्य मघानकृतेजातस्य मञ्जुनाथनामधेयस्य मृगशिरानकृतेजातस्य भूमिकानाम्याः पूराभाद्रानकृतेजातायाः लोकेशनामधेयस्य वृणीनकृतेजातस्य शशिकलानाम्याः अश्विनकृतेजातायाः सौन्दर्यानाम्याः मूलानकृतेजातायाः प्रतापनामधेयस्य चित्तानकृतेजातस्य शोभापङ्कापुरनामधेयस्य पूराषाढानकृतेजातस्य गजेन्द्रनामधेयस्य आर्द्रानकृतेजातस्य प्रसादनामधेयस्य मघानकृतेजातस्य शशि मोहनराजनामधेयस्य शतभिषानकृतेजातस्य शान्ति आचार्यनामधेयस्य मूलानकृतेजातस्य जयन्तीनाम्याः रोहिणीनकृतेजातायाः शङ्करनामधेयस्य शतभिषानकृतेजातस्य अश्वत्थनामधेयस्य पूर्वाभाद्रानकृतेजातस्य नवीनकुमारनामधेयस्य अनुराधानकृतेजातस्य अनिलकुमारनामधेयस्य कृत्तिकानकृतेजातस्य ओबळेशनामधेयस्य रोहिणीनकृतेजातस्य कुशालनामधेयस्य आर्द्रानकृतेजातस्य त्रिवेणीकोटीनाम्याः स्वातीनकृतेजातायाः उमेश मंजुनाथमेस्तनामधेयस्य स्वातीनकृतेजातस्य रविचन्द्रनामधेयस्य स्वातीनकृतेजातस्य नटराजनामधेयस्य अनुराधानकृतेजातस्य महेशनामधेयस्य मघानकृतेजातस्य श्रीनिवास निगळूरनामधेयस्य चित्तानकृतेजातस्य कृष्णयादवनामधेयस्य उत्तराभाद्रानकृतेजातस्य भानुप्रकाशनामधेयस्य पूर्वाषाढानकृतेजातस्य प्रेमाप्रकाशजन्नुनामधेयस्य मूलानकृतेजातस्य सदाशिवनामधेयस्य शतभिषानकृतेजातस्य कार्तिकनारायणस्वामिनामधेयस्य मूलानकृतेजातस्य इन्दुनागराजनामधेयस्य कृत्तिकानकृतेजातस्य सैरगुण्ठप्रामधेयस्य चित्तानकृतेजातस्य अरविन्द तिलकनामधेयस्य अनुराधानकृतेजातस्य भक्तिकोतोटिगेर्नामधेयस्य आर्द्रानकृतेजातस्य त्रिकुलपार्वती भरदवाडनामधेयस्य चित्तानकृतेजातस्य कौशिकनामधेयस्य विशाखानकृतेजातस्य नागराजभट्टनामधेयस्य अनुराधानकृतेजातस्य योगेशनामधेयस्य ज्येष्ठानकृतेजातस्य सुजितनामधेयस्य श्रवणानकृतेजातस्य आशानाम्याः विशाखानकृतेजातायाः भवानी सिद्धू नामधेयस्य मूलानकृतेजातस्य राजानां नायकनामधेयस्य आर्द्रानकृतेजातस्य अक्षतानाम्याः अनुराधानकृतेजातायाः शिवकुमारनामधेयस्य रेवतीनकृतेजातस्य कार्यप्रामधेयस्य मृगधानकृतेजातस्य बसवण्णनामधेयस्य चित्तानकृतेजातस्य अच्युत आचार्यनामधेयस्य स्थानकृतेजातस्य हरीश अनुष प्रज्ञानाम्याः लिङ्गराजनामधेयस्य रोहिणीनकृतेजातस्य ईरण्यनामधेयस्य प्रोसोर्कृतेजातस्य स्मृहानाम्याः मृगशरानकृतेजातायाः शिवकुमारनामधेयस्य श्रवणानकृतेजातस्य सुरेशनामधेयस्य शतभिषानकृतेजातस्य वेदान्तनामधेयस्य मृगशरानकृतेजातस्य हेमन्तकुमारनामधेयस्य कृत्तिकानकृतेजातस्य सन्तोषनामधेयस्य शतभिषानकृतेजातस्य दीनदयाळनामधेयस्य धरणीनकृतेजातस्य तम्मय्यनामधेयस्य स्वातीनकृतेजातस्य धीरज वासुदेव भट्टनामधेयस्य प्रोसोर्कृतेजातस्य मान्विता केशवनामधेयस्य मघानकृतेजातस्य सुमलतानाम्याः शतभिषानकृतेजातायाः रमेश भंडारी नामधेयस्य दृष्टानकृतेजातस्य बसवराजनामधेयस्य रोहिणीनकृतेजातस्य शोभानाम्याः श्रवणानकृतेजातायाः शरत् नामधेयस्य अनुराधानकृतेजातस्य राजण्डनामधेयस्य प्रोसोर्कृतेजातस्य गोपीकृष्णनामधेयस्य शतभिषानकृतेजातस्य भोजराजनामधेयस्य उत्तराषाढानकृतेजातस्य बसवराज उमेश गुडिसागरनामधेयस्य विशाखानकृतेजातस्य कलावती प्रतापनामधेयस्य मृगशरानकृतेजातस्य गोपीनाथनामधेयस्य कृतेजातस्य प्रियानाम्याः उत्तराफल्गुनीनकृतेजातस्य शिवराजस्वामिनामधेयस्य
पुष्यानकृतेजस्य वागीश अरलिनामधेयस्य रोहिणीनकृतेजस्य किरणकुमारनामधेयस्य प्रोसोनकृतेजस्य सुवर्णानाम्याः आश्लेषानकृतेजाताजाः किशन्नामधेयस्य हिरानकृतेजस्य हनुमगौड इल्लनगौड उम्मनगौडना गौडनामधेयस्य हस्तानकृतेजस्य श्यामला भट्टनामधेयस्य मूलानकृतेजस्य वेङ्कटेशनामधेयस्य मूलानकृतेजस्य प्रजानाम्याः शतविशानकृतेजातायाः शङ्करगौडनामधेयस्य पुष्यानकृतेजस्य श्रीसालीमठनामधेयस्य मघानकृतेजस्य बसवस्वामिनामधेयस्य दुराधानकृतेजस्य चेतनानाम्याः आर्द्रानकृतेजातायाः बालकृष्णबडिगेर्नामधेयस्य मघानकृतेजस्य श्राव्यानाम्याः मघानकृतेजातायाः हिरेकञ्चप्प हनुमन्तप्पनामधेयस्य शतविशानकृतेजस्य श्रीनिवासनामधेयस्य श्रवणानकृतेजस्य आशा रामेथनामधेयस्य आर्द्रानकृतेजस्य वेङ्कटसायनामधेयस्य पुष्यानकृतेजस्य कार्तिकनामधेयस्य रेवतीनकृतेजस्य रेणुकेशनामधेयस्य चित्तानकृतेजस्य सावित्रम्मानाम्याः शतविशानकृतेजातायाः ईरप्पकुम्भारनामधेयस्य रोहिणीनकृतेजस्य सिरिनाम्याः स्वातिनकृतेजातायाः रञ्जितानाम्याः उत्तराभाद्रानकृतेजातायाः मल्लिकार्जुननामधेयस्य मघानकृतेजस्य श्रीधरनामधेयस्य अश्विनीनकृतेजस्य अन्नपूर्णेश्वरीनाम्याः त्रिष्टानकृतेजातायाः रङ्गनाथनामधेयस्य ज्येष्ठानकृतेजस्य अभिलाषनामधेयस्य उत्तरा फल्गुनीनकृतेजस्य गमनानाम्याः पुष्यानकृतेजातायाः बिन्दुमाधवनामधेयस्य मूलानकृतेजस्य शमित आचार्यनामधेयस्य श्रवणानकृतेजस्य यमुनानाम्याः ज्येष्ठानकृतेजातायाः अशोकनामधेयस्य भरणीनकृतेजस्य जीवन्नामधेयस्य श्रवणानकृतेजस्य चन्द्रजित्नामधेयस्य रेवतीनकृतेजस्य अब्दुलानाम्याः मघानकृतेजातायाः गङ्गाधरनामधेयस्य दृष्टानकृतेजस्य हरीश बणकारनामधेयस्य पुरसोनकृतेजस्य प्रवीणनामधेयस्य स्वातीनकृतेजस्य मुत्तन्नकडल्नामधेयस्य रोहिणीनकृतेजस्य मोक्षितनामधेयस्य पूर्वाफल्गुनीनकृतेजस्य किरणकुमारनामधेयस्य वृषरानकृतेजस्य तेजस्विनी श्रीकान्त वज्रमट्टिनामधेयस्य रोहिणीनकृतेजस्य चन्द्रशेखरनामधेयस्य आर्द्रानकृतेजस्य हरीश दोल्तिलनामधेयस्य पुष्परोसोनकृतेजस्य प्रभाकर पीकेनामधेयस्य पुनर्वसोनकृतेजातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं श्री सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहवदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरोप्य परस्तेजशूद्रप्रेष्यत्व अन्तहीनसख्यसुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन परधारापहरण मांसादि निषिद्धभक्षणनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि आकरणनिमित्तानां महापातकानाम् उपपातकानाम् अतिपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाणसमस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः क्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्र औषधविषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवजनिततापत्रयनिवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वरस्य क्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसादसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहायाग महाप्रायश्चित्तमङ्गलशिवाराधनं च
अक्षरकोटि भजज्ञाराधनं कर्म करिष्ये इदानीं शिवाराधनं कर्म करिष्ये ॐ निर्विघ्नेन प्रथमार्थं वेदोक्तगणपतिप्रार्थनं करिष्ये ॐ भद्रं कर्णे विष्णुप्रजापदेवाः भद्रं पश्येदनाथपरिवृत्ताः श्रीगुण्डैस्तुष्टवागं दत्तनोभि विजयपदेवहितं विदायो उत्तरन्द्रोवद्धस्वराः उत्तरस्योषा विश्वेदाः उत्तरस्तार्थो अल्पनेने उत्तरबृहस्पतिर्दधातु ॐ शान्तिः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमः प्रमथोदराञ्जनन्ताय विघ्नराजनेश भगदाय श्रीवरदभूतये नमः ॐ नमो ब्रह्मणाहरये नामये शान्तपतये नमो नमो भक्तेभ्यो हरिदेवेभ्यः नमः श्रीपते गीतां नमो अभ्युजालिज्ञातये नमो हरिदेवायो हरिदेवतां क्षेत्राहं चाजवनानां पतजे नमो नमो रोहिताजस्थपतजे वृक्षाकाम्रतेर्वोर्वो मन्त्रिणे वारजारक्षाकाम्रतेर्वोर्वो भुवन्ते वारिवस्कृताजौषधेनाम्बरतेर्वोर्व उच्चैर्घोषाजाक्षे पत्तीनाम्बरतेर्वोर्वशिष्टवीताजसाम्पतजे नमः नमः सहमानाय व्याधिन आव्याधिनीनाम्बरतेर्वोर्वः शतुभाज निषङ्गिणे स्तेनाम्बरतेर्वोर्वो निषङ्गिण इषुधिपतेरस्कराणाम्बरतेर्वोर्वो वञ्चते परिवञ्चते स्ताजूनाम्बरतेर्वोर्वो निचेरवे परिचराजारण्यानाम्बरतेर्वोर्वस्त्रिकाविभ्यो दिखागम्भ्यो विश्राम्बरतेर्वोर्वो शिवभ्यो नक्तञ्जरद्भुक्तगन्तानाम्बरतेर्वोर्व उष्णीषणे गिरिचराजकृञ्चानाम्बरतेर्वोर्व इषुमभ्यो तन्वाविभ्यश्च ओ नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्तुभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च रानेभ्यश्च वो नमो नमः सुमद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो जावद्भ्यश्च वो नमो नमः सभाभ्यः सभावृद्भ्यश्च वो नमो नमो अश्वेभ्यो अश्वपदिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च गम्मतेभ्यश्च वो नमो नमो गच्छेभ्यो गच्छपदिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपदिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो कथकारेभ्यश्च वो नमो नमः क्रारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो तन्नकृभ्यश्च वो नमो नमो मृगजभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय नमः आव्याधिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तमथेभ्यश्च वो नमो नमः क्षेभ्यो गृत्सपदिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमो रथिभ्योऽर्थेभ्यश्च वो नमो नमो रथेभ्यो तथापदिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः पुराणेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशोकरद्भ्यो तन्नगरद्भ्यश्च वो नमो नमः मृगजभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीठस्तवाय च शुभदये च नमो ह्रस्वाय च वामनाय च नमो बृहदेर्वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो ग्रियाय च प्रथमाय च नमः आशवेचादिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च वस्तुन्याय च नमः स्रोतस्याय च दत्तीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरुणाय नमो मध्यमाय च अपगर्भाय च नमो निकन्याय च बुद्धिजाय च नमः श्रोभ्याय च प्रतिहर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च खल्याय च नमः श्लोक्याय च धान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च आसुरथाय च नमः शूराय च वभिन्ते च नमो ब्रह्मिणे च परोथिरे च नमो बिर्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनुन्याय च नमो निष्कवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो ऋषिङ्गिने च श्रुतिमते
च नमस्तीक्ष्णेश वेदायुधने च नमस्वायुधाय च सुधन्वने च नमस्कृत्याय च पथ्याय च नमस्तात्याय च ईप्याय च नमस्तोद्याय च रस्याय च नमो नात्याय च वैशन्ताय च नमः कूप्याय च डावट्याय च नमो वृषाय च वृष्याय च नमो वेक्ष्याय च विद्युत्याय च नम ईध्याय च तात्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमोऽग्ने वधाय च दूरे वधाय च नमो हन्त्रे च हनीसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च वयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रदरणाय च ओत्रणाय च नमः आतार्याय च आराध्याय च नमः शुष्याय च भेन्याय च नमः सिकृत्याय च प्रवाह्याय च नमः इरण्याय च प्रवध्याय च नमः किंशराय दक्षिणाय च नमः प्रवृत्ते च पुलस्ते नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च द्वेष्ठ्याय च नमः पाकं सुव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लोल्प्याय च नमः ओव्याय च सौर्म्याय च नमः पर्ण्याय च वर्णसद्याय च नमो गुरवाणाय च विघ्नते च नमः आखिरते च प्रक्षिदते च नमो किरिकेभ्यो देवान् अगमृतेभ्यो नमो क्षीणकेभ्यो नमो विचिन्मत्केभ्यो नमः आनिरतेभ्यो नमः आमीत्केभ्यः ॐ सहस्राणि सहस्रधा बाहुकोस्तव हेतजः तासामीशानो भगवः प्राचीनामखाकृति ॐ भूर्भुवस्वरों साम्बसदाशिवरुद्राणं भूर्भुवस्वरोम् आवाहयामि आवाहित साम्बसदाशिवरुद्राणवः ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यवतोदकवे नमः नमस्ते स्पृहन्वने बाहुभ्यां रते नमः यात ईश शिवतमाशिवं बभूवते नमः शिवाशरव्या जातपतजानो रुद्रवरजा याते रुद्रशिवातरोर्भौरापापकाशिनी गजानस्त्रवाचन्दपजाकृतिसन्ताभिजाकशीः यामिषं कृतिसन्तहस्ते वृषस्तवे शिवाङ्गिरित्रदाङ्कुरुमाहिकुं ते पुरुषं जगत् शिवेन वचसा त्वागिरीशाच्छापजापति यथा नस्तर्वमित्यगर यक्षमं सुमनासुत अध्यबोधदधिवक्ता प्रथमो नैव्योऽभिषक अहेकश्च सर्वान् सर्वाश्चरातुधान्यः असौ यस्ताम्रो अरुणवदभ्रसुमङ्गलः ये देवागं रुद्राभितो दिक्षुष्टुरा सहस्रशो वैशागं हेड इमहे असौ योगसर्पतिदीनग्रीवो विलोहितः उतैनं गोपादशन्दरन्वहार्यः उतैनं विश्वाभूतार्धसृष्टोदयातिनः नमो अस्तु नीलग्रीवाय सहस्राख्याय विदुरे असोजे अस्त्रत्वारोहन्तेभ्यो करन्नमः प्रमुञ्चधन्मनस्वभुजोरार्तयोर्जां याश्च ते हस्तैरवः पराता भगवोप अवतत्यधनुस्त्वगं सहस्राक्षरते सुधे विशीर्यशल्यानां मुखाशिवोरुस्वराभव विद्यन्ततः कपर्तिनो विशल्यो बाणवागं पुरा अनेकं मुस्तेर्व आपुरस्त्रिसङ्गतिः याते हेतर्म्येदुष्टमहस्ते भगवतेन्द्रोः यास्मान् विश्वतस्त्वमलक्ष्मणावरिभुजा नमस्ते स्वायुधाजानायुधाय विष्णवे शिवाभ्यां वेर्वो बाहुभ्यां तवदन्दरे परिते दन्दरो हेतिरस्मान् वर्णक्तो विश्वतः अथो य ईशुदिक्तवारे सन्निधे शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हृदमाहवेशे आन्ध्ये दिशान्तवर्तेर्मोर्मो वृक्षेभ्यो हरिकेशेभ्यो पशूनामृतेर्मोर्मः सुस्मिञ्जराय विषेवदेवधीनामृतेर्मोर्मोवभ्रजातरेन्द्रानामृतेर्मोर्मो हरिकेशायोपवीतनेक्षानामृतेर्मोर्मो भवत्रहेत्ते जगतामृतेर्मोर्मो रुद्रायात्माविने क्षेत्रानामृतेर्मोर्मः सूतायाहञ्जाजनानां पतचेर्मोर्मो रोहिताजस्थपरजेक्षानामृतेर्मोर्मो मन्त्रिणे वाणिजाजगच्छानामृतेर्मोर्मो भुवन्तदेवारिवस्त्राय उषधीनां पतचेर्मोर्मो उच्चैर्घोषाजा क्रन्दजनेर्तीनां पतचेर्मोर्मकृष्णवीताजनामृतेस्वनां पतचेर्मः नमः सहमानाय व्याधिन आव्याधिनीन् अमृतेर्मोर्मः कुभाय निषङ्गिणे स्तेनान् अमृतेर्मोर्मो निषङ्गिण ईशु धिमते तस्करान् अमृतेर्मोर्मो वञ्चते परिवञ्चते स्ताजूनामृतेर्मोर्मो निचेरवे परिचरायान्यान् अमृतेर्मोर्मः सकाभिभ्यो जिघागं सुभ्यो विष्टरामृतेर्मोर्मो शिवभ्यो नक्कन्दरद्भुकन्दान् अमृतेर्मोर्मो उष्णीषणे गिरिचराय कुरुञ्चान् अमृतेर्मोर्म इषुपद्भ्यो तन्वाभिभ्यश्च भोर्मोर्म आतन्वारेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आजच्छद्भ्यो विसृणद्भ्यश्च भो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च भो नमो नमः आसीनेभ्यश्च दानेभ्यश्च भो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो तावद्भ्यश्च भो नमो नमः समाभ्यः समापरिभ्यश्च
वो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आभ्यादिनेभ्यो विद्यन्तेभ्यश्च वो नमो उगणाभ्यश्च वो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो रूपेभ्यो रूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो ऋषिभ्योऽर्थेभ्यश्च वो नमो ऋषेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो सक्षभ्यो रथकारेभ्यश्च वो नमो पुराणेभ्यः कर्माणेभ्यश्च वो नमो पुण्यश्चेभ्यो विषादेभ्यश्च वो नमो ईशुकृभ्यो तन्मकृभ्यश्च वो नमो मृगजभ्यश्च वनिभ्यश्च वनिभ्यश्च वो नमो भवाय च रुद्राय नमः शर्वाय च पशुपतये नमो नीलग्रीवाय च चितिकण्ठाय नमः कपर्दिने चित्रकेताय नमः सहस्राक्षाय च शतसन्धने नमो गिरिशाय च विविष्टाय नमो वीरुष्टवाय च सुमने नमो अक्रस्वाय च वामनाय नमो बृहदे परशीसे नमो वृद्धाय च संवृद्धने नमो क्रियाय च प्रथमाय च नमः आशवे चाजनाय नमः शीघ्रियाय च शेभ्याय नमः ऊर्व्याय च पुण्याय नमः सोत्स्याय च दीप्याय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय वरदाय नमो मध्यमाय पकल्पाय नमो धन्याय बुद्ध्याय नमः सोभ्याय प्रतिसर्याय नमो याम्याय क्षेम्याय नमः उर्वर्याय खल्याय नमः श्लोक्याय धान्याय नमो वन्याय कक्ष्याय नमः श्रवाय प्रतिश्रवाय नमः आश्रयनाय आश्रताय नमः शूराय भिन्दते नमो ब्रह्मणे नमोथिने नमो ब्रह्मणे कवचने नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय हनन्याय नमो दृष्टवेट प्रवृषाय नमो दूताय प्रहिताय नमो शङ्कणेटे सुधिपते च नमस्तीक्ष्णेष वेटायुधने नमस्वायुधाय च सुधन्वने नमः श्रुत्याय पथ्याय नमः काट्याय दीप्याय नमः सूत्याय सरस्याय नमो नाद्याय वैशन्ताय नमः कूप्याय राट्याय नमो वर्षाय वृषाय नमो मेघ्याय विद्युत्याय नमः ईद्रजाय राट्याय नमो वात्याय रेष्म्याय नमो वास्तव्याय नमस्तुवाय नमस्तोमाय रुद्राय नमस्ताम्राय अरुणाय नमः शङ्गाय पशुपतये नमो उग्राय च भीमाय नमोऽग्रे विधाय दूरे विधाय नमो हन्त्रे रहणीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमोभवे नमः शङ्कराय च मयस्कराय नमः शिवाय च शिवतराय नमस्तीर्थ्याय कुल्याय नमः पार्याय आर्याय नमः पुत्रनाय उत्तरनाय नमः आचार्याय नाराध्याय नमः शिष्याय भेन्याय नमः सिगत्याय प्रवाह्याय नमः इरण्याय प्रवथ्याय नमः किंजलाय क्षेणाय नमः समुद्रे नमस्ते नमो गोष्ठ्याय गृह्याय नमस्तर्प्याय गेह्याय नमः काट्याय गक्ष्मनेष्ठाय नमो अकृह्याय निवेष्ठ्याय नमः स्वागुंभव्याय रजस्याय नमः शुष्क्याय हृत्याय नमो लोप्याय गौरप्याय नमः ऊर्व्याय सौर्व्याय नमः पण्ड्याय बह्नव्याय नमो प्रमाणाय विघ्नते नमः आक्षिते प्रक्षिरते नमो किरिकेभ्यो देवानागम्भदेभ्यो नमो क्षीणकेभ्यो नमो जिन्मुखेभ्यो नमः आनगसेभ्यो नमः आमीमुखेभ्यः द्रापे अन्धस्परेतनीललोहिता येषां पुरुषाणामेषां पशूनाम् अभेर्मारोपो येषां किञ्चनावद याते रुद्रशिवादनो शिवा विश्वाहभेषि शिवा रुद्रस्तभेषि प्रजानोरजीवे इमागुं रुद्राय वदने क्षत्रिराज प्रभरामहे पतिं यथा नश्यमसत्युपदे तदुत्तरे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो क्षत्रिराज नमसा विधेवते आरात्ते गोघ्नपुरुषघ्ने क्षत्रिराज तुम नमस्ते देव सुरक्षादनो अधिजरेव प्रोक्यथा दर्शनमयच्छद्गुरः तुहे श्रुतङ्गर्तसंजुवारं मृगन्नभीमवास्तुमुग्रमृणादिर्प्रेर्दस्वारो अन्ते अस्मनिभवन्तुसेनाः परिणो रुद्रस्य हेतुर्वृणक्वरित्रेटस्य मदरहाजोः अवस्थिनामखबद्धस्तनश्वमेतस्तोकाय धनजाय मृळया मीडुष्टमशिव शिवोरसुनाभव परमे वृक्षायुधारकृतिम्बधार आचरभिनाकं विभ्रदागहि विकिरीटविलोहित नमस्ते भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निभवन्दुदाः सहस्राणि सहस्रधावाकुवोस्तव हेतुजः तासामीचारो भगवत्पराधीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राणि भूम्यां तेषागुं सहस्रयोजने धन्वान्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठा अश्रवाः क्षमादनाः नीलग्रीवाश्रिकण्ठादिमुद्रा उपश्रुताः ये वृक्षे पुष्पिञ्जरानीलग्रीवाविलोहिताः ये भूतानापतिपदोभिशिखासक्यपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु पुरोदरान् ये पथाम्बतिरक्षैलपदाजितः ये तीर्थानि प्रचरन्ति ऋकावद्घोषङ्गिनः एतावन्तश्च भूयागुंधश्च दिशो रुद्राविदस्थिरे शेषागुं सहस्रजोदरे बृहन्वान्मधि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे
येति विजयशामन्नम्बातो वर्षविषवस्तेभ्यो दशप्राचेर्दशदक्षिणादशप्रदेशेर्दशोदयेर्दशोर्ध्वास्तेर्धर्मस्तेनो वृडञ्चेजं यश्च नो द्वेष्टितं ओजम्भेरधामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकञ्जनामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयितं पाशा मृत्योमर्त्याजहन्तवे तान् यज्ञस्य आसर्पानवैरामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओं नमो भगवते रुद्राज विष्णुवे मृत्युर्मे पाहि सदाशिवो महाभिषेकस्नानं समर्पयामि युवं वस्त्राणि वैवसावधाथे जवोरुचितामन्दवोरुचाः अवातिरतवृतान् विश्वारतेन मित्रावृणास्तेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सारं पुरस्तात् आयुष्यमग्रं मतिपुञ्च शुभ्रं यज्ञोपवीतं बलमस्तुतेरः यज्ञोपवीतार्थे पुष्पाक्षतां समर्पयामि गन्धद्वारान्दुरादर्शान् नित्यपुष्टां गृहिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वयेष्यं गन्धान् धारयामि ओम अर्चित प्रार्चित प्रियमेधासोर्चित अर्चन्दपुत्रिका उदवर्णधिष्णर्चित अक्षतां समर्पयामि आजनेते प्राय दूर्वारोहन्तु पुष्पणेः सदाश्च पुण्डरीकाणपुत्रस्य गृहा इमे पुष्पाणि च समर्पयामि ओम नामपूजाङ्गरिष्ये वामायिनिमा ज्येष्ठायिनिमा रौद्रीनिमा कालीनिमा कविकलनीर्मा बलविकलनीर्मा बलप्रवधन्यमनोन्मन्नीर्मा नमः समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगवत्मपीठात्मने नमः सुवर्णपीठങ്ങൾ प्यामि स्वात्मसमस्तवजं शुद्धं तामद्य परमेश्वरारण्यामि महव्यासं मूर्त्यामावाहयाम्यहम् ओं भूर्भुवस्वरों सशक्ति साङ्गसायुधवाहर परिवार सर्वालङ्कारपूरित श्री साम्रादाशमूर्तनैरवं भूर्भुवस्वरों आवाहयामि आवाहितो भव समस्तापितो भव सन्निहितो भव निरुद्धो भव अपमण्डितो भव अमृतीकरणो भव व्याप्तो भव प्रसन्नवरदो भव क्षमस्तासान्निध्यं गुरु ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवऋषि पङ्कजनाथदासपरत्रो देवता बिभ्रद्दौर्भिकुठारं मृगभजवरो सुप्रसन्नो महेशः ज्ञानालङ्कारदीप्तं सरसिजनिलयो व्याघ्रधर्मात्मवासाः ध्येयो मुक्तापरागामृतरसकलिता नृप्रवः पञ्चवक्त्रः यक्षः कोटीनकोटिघटितधुनिरोच्चष्करोत्तुङ्गबहुलिः लं पृथिव्यात्मैर्मगन्धमप्यामि आकाशात्मैर्पुष्पमप्यामि वायुवात्मैर्महाधूपमप्यामि नैवेद्यमप्यामि संसोमात्मने ताम्बूलं समर्पयामि गन्धानि पञ्चोपचारी सम्पूज्य सकलाराधनैस्वर्तमस्तु द्वादशापूजाङ्गरिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभत्वनाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि ॐ महागणाधीश्वराय नमः ॐ साम्प्रदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धपुष्पाक्षतान् समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्पन्नगन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रिवर्तनयुक्तं बन्धेराजोचितं मया दीपं ग्रहाण देवेश त्रैलोक्यमितावः दीपं दर्शयामि विश्वामित्र ऋषिः गायत्री छन्दस्य विदा देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् क्षमवृती भव सत्यं त्वर्तेन परिषिञ्चामि इदं नालिकेरखण्डं च ब्रह्माफलं च महानिवेद्यं निवेदयामि तत्सदव्रतमस्तु अमृतोपस्रमसै स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षितामध्ये मध्ये अमृतपानीयं समर्पयामि साम्बसदाजवरुद्राम श्रीं महागणाधीश्वराय नमः समर्पित नालिकेरखण्डं च रम्भाफलं च महानिवेद्यं विसर्जयामि कुम्भोदनाय महातृप्तिरस्तु देश्वराय महातृप्तिरस्तु नैवेद्यं समर्पयामि ताम्बूलं समर्पयामि प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः ॐ पात्रं
राष्ट्रं धारयतां ध्रुवम् वेदोक्तकर्पूरमङ्गलनीराजनैर्दर्शयामि ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनाभुवमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः राजाधिराजाय प्रसह्य साहिने नमोऽयं वै श्रवणाय कुम्भे समेकाभाङ्कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः परिजाप्त्या अनन्तराय सर्वस्तोमोतिरात्रौत्तममहद्भवति सर्वस्याप्ति सर्वस्य जित्ति सर्वमेव तेनाप्नोति सर्वं जगति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिरे तस्य यः परः स महेश्वरः संवसदाशुद्रान् महागणाधीश्वरान् नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि धर्मान्तरकृतानि च तानि गणेशन्ति प्रदक्षिणपदे पदे पापोऽहं पापकृत्मात्मं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिण नमस्कारादि सर्वोपचार पूजा समर्पयामि पश्चात् प्रसन्न पूजां करिष्ये ओम महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभद्राय नमः कृत्तिवासदे नमः कामाङ्कनाथनाय नमः देवदेवेशाय श्रीकण्ठाय नमः हराय नमः पार्वती प्रदे नमः रुद्राय नमः शिवाय नमः प्रसन्न पूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः घनादाय नमः गणाधिपान् धूम्रकेतवे गणाध्यक्षाय नमः हालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजा प्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्यादनामोक्त्यापूजाक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्देतमच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्टाय स्वतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु काजेन वाचा मृतेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमीद्यत्सकलं परस्मै सदाशिवाय समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रियतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञा विद्यां बुद्धिं श्रियं बलम् आयुष्यं धैर्यमारोग्यं देहि मे परमेश्वर ॐ इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था वदानिशगं श्रीषद्विश्वे देवास्तु उक्तवाचः पृथिवीवादं वावाहिगं श्रीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोरुपदन्तु ॐ शान्तिः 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 हरिः ॐ